ಆಂಜನೇಯನ ಈ ಮಂತ್ರವನ್ನು ಕೇಳುವುದರಿಂದ ಧೈರ್ಯ ಶಕ್ತಿ ಜ್ಞಾನ ಮತ್ತು ರಕ್ಷಣೆಯನ್ನು ನೀಡುತ್ತದೆ ಹೊಸ ಉದ್ಯೋಗವನ್ನು ಮತ್ತು ಜೀವನದಲ್ಲಿ ಯಶಸ್ಸನ್ನು ನೀಡುವ ಶಕ್ತಿಯನ್ನು ಈ ಮಂತ್ರವು ಹೊಂದಿದೆ ಪ್ರತಿದಿನ ಈ ಮಂತ್ರವನ್ನು ಕೇಳುವುದರಿಂದ ನಕಾರಾತ್ಮಕ ಶಕ್ತಿಗಳು ಕೆಟ್ಟ ಆಲೋಚನೆಗಳು ದುಷ್ಟಶಕ್ತಿಗಳು ನಮ್ಮ ಹತ್ತಿರವೂ ಸಹ ಸುಳಿಯುವುದಿಲ್ಲ ನಿದ್ದೆಯಿಂದ ಎದ್ದೇಳುವುದು ಖಾಬರಿ ಚಡಬಳಿಕೆ ಇವುಗಳಿಂದ ಮುಕ್ತಿ ಸಿಗುತ್ತದೆ ಬನ್ನಿ ಹಾಗಾದರೆ ಶ್ರೀ ಆಂಜನೇಯನ ಈ ಮಂತ್ರವನ್ನು ಕೇಳಿ ಆಂಜನೇಯನ ಆಶೀರ್ವಾದ ಪಡೆಯಿರಿ ಓಂ ಶ್ರೀ ಬಜ್ರದೇಹಾಯ श्रीवज्रदेहाय रामभक्ताय वायुपुत्राय नमोस्तु वायु ते ॐ श्रीवज्रदेहाय रामभक्ताय वायुपुत्राय नमोस्तु ते ॐ श्रीवज्रदेहाय रामभक् ओ, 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 श्री वज्रदेहाय रामभक्ताय वायुपुत्राय देहाय रामभक्ताय वार भक्ताय वायुपुत्राय नमोस्तु ते ॐ श्रीवज्रदेहाय रामभक्ताय वायुपुत्राय नमोस्तु ते श्रीवज्रदेहाय रामभक्ताय वायुपुत्राय नमोस्तु ते ॐ श्रीवज्रदेहाय रामभक्ताय वायुपुत्राय नमोस्तु ते ॐ श्रीवज्रदेहाय रामभक्ताय य नमोस्तु ॐ श्री वज्रदेहाय रामभक्ताय वायुपुत्राय नमोस्तु ते ॐ श्री वज्रदेहाय रामभक्ताय वायुपुत्राय नमोस्तु ते देहाय रामभक्ताय वायुपुत्राय नमोस्तु ते ॐ श्रीवज्रदेहाय वज्रदेहाय रामभक्ताय वायुपुत्राय नमोस्तु ते ॐ श्रीवज्रदेहाय वज्रदेहाय रामभक्ताय रामभक्ताय वायुपुत्राय नमोस्तु ते ॐ श्रीवज्रदेहाय रामभक्ताय वायुपुत्राय नमोस्तु ते वज्रदेहाय रामभक्ताय वायुपुत्राय नमोऽस्तु ते पुत्राय नमस्तुते ॐ श्री वज्रदे

वज्रदेहाय रामभक्ताय वायुपुत्राय नमोस्तु ते ॐ श्री वज्रदेहाय रामभक्ताय वायुपुत्राय नमोस्तु ते न्ताय वायुपुत्राय नमस्तु ते श्रीवज्रदेहाय रामभक्ता भक्ताय वायुः रामभक्ताय वायुपुत्राय नमोस्तु ते ॐ श्री वज्रदेहाय रामभक्ताय वायुपुत्राय नमोस्तु ते ॐ श्री वज्रदेहाय रामभक्ताय वायुपुत्राय नमोस्तु ते श्रीवज्रदेहाय रामभक्ताय वायुपुत्राय नमोस्तु ते ॐ श्रीवज्रदेहाय रामभक्ताय वायुपुत्राय नमोस्तु ते ॐ श्रीवज्रदेहाय राम नम् श्री वज्रदेहाय राम देहाय रामभक्ताय वायुपुत्राय नमोऽस्तु ते वायुपुत्राय नमोऽस्तु ते